रामो राजा मने सदा विजयते, रामम रमेशम भजे। रामेणाभिहता निशाचर चमूहु, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचानूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अर्जुन उवाच, कथं भीष्ममहं संख्ये, द्रोणं च मधुसूदन, इष्भिः प्रतियोत्स्यामि पूजार्हवरिसूदन। गुरून् हत्वा हि महानुभावान्, श्रेयो भोक्तुं भैक्ष्यमपीह लोके। हत्वार्थकामांस्तु गुरूणिहैव, भुञ्जीय भोगान् रुधिरप्रदिग्धान्। रिसाइट द श्लोक, देन आई विल कॉल श्लोक। न चैतद्विद्मः कतरन्नो गरीयः, यद्वा जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामः, तेव स्थिताः प्रमुखे धार्तराष्ट्राः। श्लोक न चैतद् न चैतद् विद्मः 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 कतरन्नो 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 गरीयः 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 यद्वा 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 जयेम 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 यदिवानो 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 जयेयुः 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 यानेव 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 हत्वान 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 जिजीविषामः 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 देव स्थिताः प्रमुखे तेवस्थिताः प्रमुखे तेवस्थिताः प्रमुखे धार्तराष्ट्राः धार्तराष्ट्राः धार्तराष्ट्राः। उत्तमं। श्री उमालक्ष्मी भगिनी। न चैतद्विद्मः कतरन्नो गरीयः कतरन्नो गरीयः न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः। यद्वा जयेम यदि वा नो जयेयुः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा
जिजीविषामः याने वहत्वान जिजीविषामः याने वहत्वान जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः देवस्थिता प्रमुखे धार्तराष्ट्राः देवस्थिता प्रमुखे धार्तराष्ट्राः उत्तमं भगिनि मालती भगिनि न चैतद्विद्मः कतरन्नो गरीयः यद्वाजयेम यदि वानो जयेयुः न चैतद्विद्मः कतरन्नो गरीयः यद्वाजयेम यदि वानो जयेयुः न चैतद्विद्मः कतरन्नो गरीयः यद्वाजयेम यदि वानो जयेयुः याने वहत्वान जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः याने वहत्वान जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः याने वहत्वान जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः प्रतिभा भगिनी न चैतद्विद्मः कतरन्नो गरीयः यद्वाजयेम यदि वानो जयेयुः याने वहत्वान जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद् विद्मः कतरन्नगरीयः यद्वाजयेम यदि वा न जयेयु यानेन हत्वा न जिजीविषामः तेवस्थिता प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो न चैतद् विद्मः कतरन्नो गरीयः इट इज नॉट मह न चैतद् विद्मः इट इज नॉट मह भगिनी न चैतद् विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयु जयेयुः यद्वा जयेम यदि वा नो जयेयुः यानेन हत्वा न जिजीविषामः यानेव हत्वा न जिजीविषामः तेव स्थिता प्रमुखे धार्तराष्ट्राः देव स्थिता प्रमुखे धार्तराष्ट्राः इट इज स्थाः प्रमुखे स्था प्रमुखे देव मंगल भगिनी आम न चैतद्विदं सॉरी न चैतद्विदं कतरन्नो गरीयः यद्वा जयेम यदि वानो जयेयुः
याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः. आम भगिनि न चैतद्विद्मः कतरन्नो गरीयः. आम न चैतद्विद्मः कतरन्नो गरीयः. कतरन्नोगरीयः. अस्तु सीतारामन् महोदय. नचैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः. आम् उत्तमं महोदय. सुवर्णा कामत् भगिनी. नमस्कारम. न चैतद्विद्मः कतरनो गरीयः यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जिजीविषमाः तेवस्थिताः प्रमुखे धार्तराष्ट्राः. अस्तु भगिनि, कैन यू रिपीट आफ्टर मी? यस. न चैतद्विद्मः कतरन्नो गरीयः. न चैतद्विद्मः कतरन्नो गरीयः. कतरन्नो गरीयः. कतरनो गरीयः. नो भगिनी, इट इज नॉट कतरनो, इट इज कतरन्नो. इज इट ओके? हेलो. आम भगिनी, कतरन्नो गरीयः. सुवर्णा कामत् भगिनी. अस्तु, अल्का बंसल भगिनी. आम. न चैतद्विदमः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेवस्थिता प्रमुखे धार्तराष्ट्राः. फर्स्ट लाइन, न चैतद्विद्मः कतरन्नो गरीयः. न चैतद्विद्मः, इट इज नॉट विदम, इट इज विद्म. विद्म, ओके. न चैतद्विद्म विद्म विद्म
कतरन्नो गरीयः प्रमुखे धार्तराष्ट्राः सम्यक् राधा भगिनी न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि भानो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धातराष्ट्राः स्थिताः प्रमुखे धातराष्ट्राः उत्तमं सुजाता देशमुख भगिनी न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव त्वान जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः स्वरित स्वरित नचैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः दिलीप महोदय न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः धार्तराष्ट्राः आम् उत्तमं ध्यानदा आम् न चैतद्विद्मः कतरन्नो गरीयः यद्वाजयेम यदि वानयो स्थिताः प्रमुखे धार्तराष्ट्राः आम् उत्तमम् धन्यवादः आम् अभिर् अबिर आद्या अस्तु नीलवेणी भगिनी अहम् अस्ति आद्या आम् अस्तु वदतु न चै न चै
नचैतद्विद्मः कतरन्नो गिरियः यद्वा जयम यदि वा नो जययुः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः एंड इन द फर्स्ट लाइन गरीयः Can you see the second line? Yadva jayima. Yadva jayima yadiva no jaye jayeyu. Yadva jayema. Yadva jayema yadiva no jayeyu. Uttamam. Bhumi Patil Bhagini. नचैतद्विद्मः कतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः याने वहत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः नचैतद्विद्मः कतरन्नो गदरन्नो गरीम यत् जयमे यदि वा नो जायेहु जयेहु यादे यादे वगत्वा न जिजी विषामः तेवस्थिता प्रमुखे धार्तराष्ट्राः न चैतद्विद्म गतरन्नो गरीयः यद्वा जयेम यदि वा नो जयेयुः जयेम यदि वा नो जयेकु जयेयुः जयेयुः यावे यावे हत्वा जीजि यानेव भगिनि यानेव हत्वा न जीजि विषामः ते நீங்க இந்த 1, 2, 3, 4 ரூல் மட்டும் கொஞ்சம் பாத்துக்கோங்க as to I feel this verse is difficult for everyone so I'll let me do it again Varsha Nachaitad Nachaitat Vidmah. Here, for this is for everyone. When the visargam is followed by ka, that is pronounced as if Vidmah Katarano. Okay? Katarano. विद्मन् कतरन्नो
विद्मः कतरन्नो विद्मन् कतरन्नो देयर इज नो न ओवर हियर इट इज जस्ट विद्मः कतरन्नो विद्मः कतरन्नो गरीयः गरीयः गरी यद्वा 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 जयेम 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 यदिवानो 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 जयेयुः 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 यानेव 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 हत्वा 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 नजिजीविषामः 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 तेवस्थिताः प्रमुखे धार्तराष्ट्राः उत्तमम् मैम वन टाइम आई कैन रिसाइट यस यू कैन रिसाइट ओके मैम न चैतद्विद् Before that, I'll just say this to everyone. This is for everyone. So here, Nachaitad Vidmah Katarano. So when the visargam is followed by ka, that pronunciation, that visargam pronunciation will be Ich Vidmah Katarano. Half a sound. Okay. 1 minute. Then Tevasthita. In the last line, Tevasthitaf Pramukhe. Here, visargam is followed by pakaraha. So, there will be an if sound. Sthitaf pramukhe. So, here, I request everyone not to say nachaitad vidmaha katarano. It is vidmah katarano. Same way, teva sthitaf pramukhe. As to, I think there is no doubts. Varsha, you can recite. Okay, ma'am. Nachaitad vidmaha vidmah. करन्नो गरीयः यद्वा जयेम यदिवानो जयेयु जयेयुः जयेयुः याने हत्वा यानेव यानेव हत्वा न जीजी विषामः जीजी विषामः फर्स्ट जी इज शॉर्ट देन द सेकंड जी इज दीर्घम जीजी विषामः न जीजी विषामः तेवस्थिता प्रमुखे धार्तराष्ट्राः आम उत्तमम् अस्तु समयः जातः so others please practice this shloka because it is a little tough only nachaitad vidmah kataran so please listen to the audio and practice so it will be easy I will recite the shloka once again nachaitad vidmah katarano gariyah यद्वा जयेम यदिवानो जयेयुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः
So everyone please practice this shloka. विसर्ग बिंदु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन।